वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतप्रथितप्राण प्राणनो वासवार्यः अपान्विधिरनिष्ठानमप्रमत्तप्रतिष्ठितः स्कन्दस्कन्दधरो धूर्यो वरदो वायुवाहनः वासुनाभोरविन्दाक्षकृतज्ञैवात्मा सर्वज्ञो ज्ञानमुतो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदश्रीसखाध्यक्षो महाशङ्करोहितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्करो भूतिर्विशोकशोकनाशनः अर्चिष्मादर्चितः कुम्भो विशुद्धात्मा विशो गतिरथः प्रद्युम्नो हितविक्रमः कालनेमिनिहावीरः शौरेशूरजनेशादः कान्तकृतागमः अनिर्देश्य पूर्विष्णुर्वीरोऽनन्तो धनञ्जयः एको नश्चलश्चलमेधाधराधरः वेदो वृषो द्विधरः सर्वशस्त्रभृतां वरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्वायुश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपाद समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो माकृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभस्रोचनः अर्को वाजसनशृङ्गे जयन्तः सर्वविद्यै सुवर्णबिन्दुरक्षो।